नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं
त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः, नर्मदायै नमो निशि। नमोऽस्तु नर्मदे तुभ्यं, त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः, नर्मदायै नमो निशि। नमोऽस्तु नर्मदे तुभ्यं, त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः, नर्मदायै नमो निशि। नमोऽस्तु नर्मदे तुभ्यं, त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः, नर्मदायै नमो निशि। नमोऽस्तु नर्मदे तुभ्यं, त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः, नर्मदायै नमो निशि। नमोऽस्तु नर्मदे तुभ्यं, त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः, नर्मदायै नमो निशि। नमोऽस्तु नर्मदे तुभ्यं, त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः, नर्मदायै नमो निशि। नमोऽस्तु नर्मदे तुभ्यं, त्राहि मां विषसर्पतः। नर्मदायै नमः प्रातः, नर्मदायै नमो निशि। नमोऽस्तु नर्मदे तुभ्यं, त्राहि मां विषसर्पतः। यज्ञो निःश्रेष्ठतमं कर्म